హరే శ్రీనివాస ఆర్యాశతకం 26వ శ్లోకం నుంచి. మోదిత మధుకర విశిఖం స్వాదిమ సముదాయ సారకోదండం ఆదృత కాంచీఖేళనం ఆదిమమారుణ్య భేదమాకలయే ఉరరీకృత కాంచీపురీం ఉపనిషదరవిందకుహర మధుధారాం ఉన్నమ్రస్తనకలशीं उत्सवलहरीमुपास्महे शम्भोः येन शिशुदीर्घलोचनं येनः परिपन्थि सन्ततन्नमताम् एकाम्रनाथजीवितम् एवं पददूरमेकमवलम्बे स्मयमानमुखं काञ्ची अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषि काञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते जनो मनोऽयं कुलगिरिपरिबृढकुलैकमणिदीपे वीक्षे महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहम् कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भं कुट्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपथं शम्भुसुकृतसंभारैः अङ्कितकचेन केनचि अन्धं करणौषधेन कमलानाम् अन्तःपुरेण शम्भो अलङ्क्रिया कापि कल्पते काञ्च्याम् अलङ्क्रिया कापि कल्प्यते काञ्च्याम् उररीकरोमि सन्ततम् ऊष्मळफालेन लालितं पुंसा उपकम्पमुचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसंलापसारयाथार्थ्यम् पुञ्जितकरुणमुदञ्चित सिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जिरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भो लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरै मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षोम् आमाङ्गतटीं वशं वदीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षी बाधाकरीं भवाब्धे आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयाम्यन्तः शशधरा कलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठी निलयां वलयाङ्कसुन्दरीमम्बाम् शर्वादिपरमसाधका गुर्वाणीताय कामपीठजुषे सर्वाकृतये शोणिमा गर्वाय समर्प्यते हृदयम्
समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किन्तु तादात्म्यम् जन्तोस्तव पदपूजना सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धोरम्भस्सु बम्भ्रमीति शिला कुण्डलिकुमारि कुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनिगुहारणिगुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहंता त्वमहंता भ्रमयसि कामाक्षि शाश्वती विश्वम् शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्ठं च युवतिबिम्बोष्ठं कामपरिपन्थि कामिनी कामेश्वरि कामपीठमध्यगते कामदुघुभवकमले कामकले कामकोटिकामाक्षी मध्ये हृदयं मध्ये निटलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुकचन्द्र समभां नमामि कामाक्षीम्।